सर्वेभ्य भागवत रसरसिकेभ्य सुप्रभातम् नमांसि भूयांसि। यदा नारदेन कुमाराः कथिताः, सनकसनन्दनसनातनसनत्कुमाराः कथिताः, हे ऋषयः, हे मुनयः, श्रीमद्भागवते कथा श्रवणे किम् अत्यधिकं वैशिष्ट्यमस्ति येन यया कथया त्रयाणाम् अपि जागरणं भविष्यति इति। यतो हि श्रीमद्भागवत कथायां तु श्लोके श्लोके पदे पदे वेदस्य एव अर्थः प्रतिपादितः अस्ति। वेदवेदान्तघोषैः गीतापाठैश्च तु मया पूर्वमेव प्रयासः कृतः, किञ्च ते ज्ञानवैराग्यभक्तिः एते त्रयः अपि न जागृताः। अस्मात् कारणात् किम् अत्यधिकं वैशिष्ट्यमस्ति श्रीमद्भागवतशास्त्रे, कृपया मां बोधयन्तु। तर्हि तेन पुनः प्रार्थना कृता, किमुक्तं शृण्वन्तु। छिन्दन्तु संशयं हयेनं भवन्तो मोघदर्शनाः, विलम्बो नात्र कर्तव्यः, शरणागतवत्सलाः शरणागतवत्सलाः। नारद उवाच, हे कुमाराः, हे ऋषयः, भवन्तो अमोघदर्शनाः सन्ति। अमोघ इत्युक्ते मोघ न इति अमोघ। येषां दर्शनं रिक्तं न भवति, येषां दर्शनस्य फलं रिक्तं न भवति, निष्फलं न भवति, तादृशाः जनाः अमोघदर्शनाः। अतः हे ऋषयः, भवन्तः अमोघदर्शनाः सन्ति। मया भवतां दर्शनं कृतम्, अतः एतत् दर्शनं रिक्तं न भविष्यति इति मम चिन्तनम्। तथा च भवन्तः शरणागतवत्सलाः सन्ति। एकवारं यः कोऽपि भवतः शरणम् आगच्छति तर्हि भवन्तः वत्सलाः भवन्ति। भक्तान् प्रति, भक्तं प्रति वत्सल हृदययुक्ताः भवन्ति। अतः हे ऋषयः, भवन्तः शरणागतवत्सलाः सन्ति, अहं भवतां शरणेषु अस्मि। भवन्त एव मम गतिः इति। कृपया एनं संशयं छिन्दन्तु। यः संशयः मम हृदये उत्पन्नः, कथं भागवतकथा श्रवणेन च त्रयाणां जागरणं सम्भवम् इति संशयं छिन्दन्तु, विनाशयन्तु, दूरीकुर्वन्तु। नात्र कर्तव्यः विलम्बो नात्र कर्तव्यः, अत्र अस्मिन् समये अधिकः विलम्बः न करणीयः। यतो हि बहु विलम्बेन अहं प्रतीक्षां कर्तुं न शक्नोमि। मया बहु प्रयासः कृतः, कृपया शीघ्रमेव सः उपायः कथनीयः,
स संशयः नाशनीयः यः संशयः मम हृदये उत्पन्नः। यतो हि साधूनां दर्शनं कदापि मोघः न भवति, मोघं न भवति, रिक्तं न भवति। साधूनां दर्शनं तु पुण्यं भवति, पुण्यकरं भवति, पुण्यप्रदं भवति। उक्तमपि साधूनां दर्शनं पुण्यं तीर्थभूताहि साधवः तीर्थं फलति कालेन सद्य साधु समागमः। हे ऋषयः, हे कुमाराः, हे मुनिश्रेष्ठाः, ये साधवः भवन्ति तेषां दर्शनं पुण्यप्रदं भवति। तीर्थानि तु समयेन फलं यच्छन्ति, परञ्च साधूनां दर्शनं शीघ्रमेव पुण्यप्रदं भवति, शीघ्रमेव लाभकारी भवति इत्युक्त्वा नारदेन प्रार्थना कृता, धन्यवादाः, नमांसि भूयांसि।